विश्वविद्यालयस्य सदाशिवपरिसरस्य ये विदेशकमहाभागाः प्रोफेसर बनवाली विश्वनाथ महाभागाः तेपि समुपस्थिताः सन्ति। एवं च ये अस्माकं परिसरस्य सदाशिवपरिसरस्य सहनिदेशकवर्याः प्रोफेसर विजयपाल कस्वा महाभागाः तेपि समुपस्थिताः वर्तन्ते। एवं च ये बालछात्रावासस्य अध्यक्षाः प्रोफेसर महेश कुमार महाभागाः तेपि समुपस्थिताः वर्तन्ते। एवं च अस्माभिः सह बालिकाछात्रावासस्य अध्यक्षाः डॉक्टर स्वागत महांती वर्याः अपि समुपस्थिताः सन्ति। एते समेपि सम्प्रार्थन्ते यत् आगत्य कृपया मञ्चम् अलङ्कुर्वन्तु इति। आचार्याः प्रोफेसर मदनमोहन झा वर्याः विदेशकवर्याः बनवाली विश्वनाथ महाभागाः सहनिदेशकवर्याः प्रोफेसर विजयपाल कस्वा महाभागाः बालछात्रावासस्य अध्यक्षवर्याः महेश कुमार महाभागाः बालिकाछात्रावासस्य अध्यक्षवर्याः डॉक्टर स्वागत महांती वर्याः एते समेपि अनुरोधन्ते कृपया मञ्चम् अलङ्कुर्वन्तु इति। आचार्याः चेहरा अच्छे से इदानीं अस्माकं शिष्टजन परम्पराम् अनुसृत्य अस्माकं सनातन परम्परां च पुनरीकृत्य इदानीं समेपि आचार्याः अतिथयश्च निवेद्यन्ते यत् प्रदीप प्रज्वलन पुरस्सरं कार्यक्रमम् अमुम् आरम्भं कुर्वन्तु इति। आचार्याः एवं च रुद्रप्रसादः आह्वयते आगत्य वेदध्वनिं करोतु इति। रुद्रप्रसादः प्राक्सत्कृत्यवर्षः। श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते धेनामभिक्रियवतु। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जालवेदो मावः तां मावः जालवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीषु सदाम् कांसोऽस्मितां हिरण्यप्राकारामाद्राञ्जुलन्दीं वृत्तां दर्पयन्तीं पत्ते स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासा यशसा ज्वलन्तीं प्रियं लोके देवदुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां वृणे। हरिः ओम्। प्रोफेसर मदनमोहन झा महोदयानां स्वागतं कुर्वन्तु इति मम निवेदनम्। सर्वेषां सर्वेभ्यः छात्रेभ्यः निवेदनमस्ति यत् कर्तारौ पुरस्सरं तेषां महोदयानां स्वागतं कुर्वन्तु। किञ्च ये भवन्ति आशुकवयः मुनिः यदा तिष्ठति शान्त कान्त सरल स्वभावयुक्ताः ये भवन्ति ते भवन्ति अस्माकं परिसरस्य निर्देशकाः। येषां मार्गदर्शनेन अयं कार्यक्रमः प्रचलति। प्रोफेसर बनवाली विश्वनाथ महाभागाः अहं निवेदयामि छात्रावास
अस्मिन् परिसरे परन्तु अयम् अवसरः प्रथमवार अस्माकं यशस्विना कुलपति इदानीं अस्मिन्नेव क्रमे अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्री सदाशिवपरिसरस्य ये मुख्यभूताः मेरुभूताः सन्ति अस्माकं विदेशवर्याः प्रोफेसर् वनवादिविश्वमहाभागाः ते महोदयाः सम्प्रार्थन्ते कृपया आगत्य स्वास्य वचोभिः अस्मान् अनुगृह्णन्तु आचार्य नीलाचल निवासाय नित्याय परमभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अस्माकं परिसरस्य एकः महान् अवसरः प्रमोदस्य अवसरः यत् एकः एतादृशः कार्यक्रमः इदानीम् आयोज्यते तस्य अभिधानं भवति परिस्पन्दः। परिस्पन्दः इत्युक्ते छात्रावासदिवसमहोत्सवः। यथा संयोजकैः शैक्षिकप्रतिष्ठानैः सूचितः प्रतिपरिसरम् एषः कार्यक्रमः आयोज्यते। अस्माकं मान्यानां कुलपतिमहोदयानाम् आचार्य श्रीनिवासवर्गेणि महोदयानाम् अयं कश्चन नवीनः उपक्रमः यत् प्रतिवर्षम् एकवारं छात्रावासदिवसमहोत्सवः भवेत्। यथा वार्षिकमहोत्सवः भवति सर्वेषां छात्राणां कृते तथैव छात्रावासिकछात्राणां कृते कश्चन महोत्सवः छात्रावासदिवसमहोत्सवः आयोजितः भवति। तदनुसारं तद्निर्देशानुसारं वयमपि अस्माकं परिसरे अयं कार्यक्रमः आयोज्यते। यथा संयोजकमहोदयैः उक्तं 23 दिनाङ्कात् आरभ्य 28 दिनाङ्कं यावत् मार्च मासस्य अयं कार्यक्रमः आयोज्यते। तस्य कार्यक्रमस्य एतदस्ति सम्पूर्तिसत्रम्। अस्य कार्यक्रमस्य स्टॉल लगे स्टॉल
क्षमां याचे वस्तुतः प्रायः कार्यक्रमसमये भगवान् आगच्छति चेत् वयं प्रसीदामः परन्तु कुलपतिमहोदयाः दूरभाषः आसीत् एते श्वः अत्र आगच्छन् तेषां कार्यक्रमविषये सूचना आसीत् अत एव सा सूचना अस्माभिः ग्रहणीया आसीत् अतः मध्ये विरामं गृहीत्वा अहं मदीयम् उद्बोधनम् इदानीं पुनः प्रारभे यथा भवन्तः पश्यन्ति जानन्ति च अस्माकं परिसरः उत्सवप्रियः परिसरः उत्सवप्रियः इत्युक्ते छात्राः उत्सवप्रियाः छात्राः यदि उत्सवप्रियाः भवन्ति तर्हि परिसरोऽपि उत्सवप्रियः भवति परन्तु अस्माकं विश्वविद्यालयः उत्सवप्रियः किन्तु पुरीपरिसरः अधिकतया उत्सवप्रियः अस्ति एतत् अस्माकं सौभाग्यमेव प्रतिदिनं कश्चन कार्यक्रमः कस्यचित् प्रसङ्गे भवत्येव मार्च् मासान्ते तु कार्यक्रमबाहुल्यं वर्तते तथापि ये कार्यक्रमाः मार्च् मासे आयोजनीयाः इति निर्देशः आसीत् ते सर्वेपि कार्यक्रमाः अस्माभिः आयोज्यन्ते ह्यस्तनं कालं यावत् नैके कार्यक्रमाः आसन् अद्यापि कार्यक्रमः अस्ति श्वः अपि विश्वसंस्कृतसम्मेलनम् अत्र अस्मिन् परिसरे केन्द्रीयसंस्कृतविश्वविद्यालयस्य तथा लोकभाषाप्रचारसमितेः संयुक्ततत्त्वावधानेन आयोज्यते अतः छात्राः समीपे आचार्याः निवेद्यन्ते ते सर्वे श्वः अपि अत्र उपस्थिताः भवन्तु छात्रावासमहोत्सवविषये अस्माकं पूर्ववक्तृभिः संयोजकैः आचार्य मदन मोहन झा महोदयैः शैक्षिक अधिष्ठातृभिः छात्रकल्याण अधिष्ठातृभिः सर्वं स्पष्टीकृतं बहु वक्तव्यं नापि उत्सवं वयं पालयामः किन्तु अनुशासन अन्तर्गतम् अनुशासनमपि आवश्यकं विश्वविद्यालये अनुशासनम् आवश्यकम् अत एव निदेशकमहोदयस्य दायित्वं भवति सर्वत्र अनुशासनं यथा तदर्थं प्रयत्नः अस्माभिः एव करणीयः मम एव दायित्वं भवति परिसरे अनुशासनं कथं भवेत् नियमानां पालनं कथं भवेत् एतद् विषये अहं सचेतनः भवामि अहमपि छात्रप्रियोऽस्मि छात्रवत्सलोऽस्मि तत्र सन्देहः नास्ति किन्तु मम दुर्दायित्वं भवति तदपि मया अङ्गीकर्तव्यमस्ति पालनीयमस्ति अतः अनुशासनं पालयित्वा अस्माभिः उत्सवः आयोजयितुं शक्यते सर्वे कार्यक्रमाः आयोजयितुं शक्यन्ते यथा कालं यथा नियमं सर्वे कार्यक्रमाः भवितुम् अर्हन्ति भवन्त्येव न कश्चन कार्यक्रमः अस्माभिः त्यक्तः परन्तु समयात् पूर्वं न किमपि भवति समये आगते सर्वं भवति अतः प्रतीक्षा करणीया धैर्यं धारणीयम् अस्मिन्नेव क्रमे वयम् अद्य अस्माभिः यः कार्यक्रमः आयोज्यते इदानीं तत्र छात्राणाम् इच्छा आसीत् तत् 5 दिवसात्मकः अयं कार्यक्रमः भवेत् 23 दिनाङ्कात् 28 दिनाङ्कं यावत् मया उक्तं तर्हि अध्ययनार्थम् अस्माकम् अवसरः आवश्यकः अतः दिनद्वयात्मकः भवतु अन्येषु परिसरेषु दिनद्वयात्मकः भवति अस्माकं परिसरे छात्रसंख्या भूयसी वर्तते अतः अत्र एकं दिनम् अधिकं भवति चेत् नास्ति हानिः दिनद्वयात्मकः अयं कार्यक्रमः आयोज्यते अस्माकं कुलपतयः सन्ति एते छात्रकल्याण अधिष्ठातारः अपि भवन्ति एकं निवेदनं
अहं कर्तुम् इच्छामि अस्मात् मञ्चात् यत् सर्वेषां परिसराणां कृते समान एव राशि सर्वेषां कार्यक्रमाणां कृते भवतु इति नियमः विश्वविद्यालये न भवति। जब कमपि कार्यक्रमं वयम् आयोजयामः तत्र छात्रसङ्ख्या दृष्ट्या अस्ति अग्रेपि भवेत् एतत् अस्ति इति अस्माकं सौभाग्यम् अग्रेपि तथैव भवेत्। यदि छात्रावास कार्यक्रमः अस्ति यस्मिन् परिसरे छात्राणां संख्या अधिका वर्तते तत्र राशिः अधिका भवेत्, यत्र न्यूना संख्या अस्ति तत्र एवं जातम् अस्मिन् वर्षेपि जातम् अग्रे एतत् भविष्यति इति अहं विश्वसिमि। लोकतयः महन्तः कृपालवः सन्ति, दयालवः सन्ति, एते परामर्शकाः अपि दयालवः सन्ति, अतः एतत् सर्वं सम्भविष्यति। पश्यन्तु सर्वेषां कार्यक्रमाणाम् एकं भाग्यं भवति, कार्यक्रमाणामपि भाग्यं भवति। तद् भवतः कार्यक्रमस्यापि भाग्यं सौभाग्यमस्ति यत् उद्घाटनदिवसे सौभाग्यम् अस्मासु अतिथिरूपेण आचार्याः सदानन्द दीक्षित महोदयाः सम्प्राप्तः, अकस्मात् सम्प्राप्तः, आचार्याः निरञ्जन साहु महोदयाः अकस्मात् सम्प्राप्तः, तेषाम् उपस्थितौ परिमाणमर्याम् उपस्थितौ सः कार्यक्रमः सम्पन्नः। अद्यापि पश्यन्तु, अद्यापि तथैव सौभाग्यम् अस्माकं वर्तते। सुदूर राजस्थानप्रदेशात् ये अत्र कार्यान्तरेण सम्प्राप्ताः सन्ति इति वयं जानीमः। यः कार्यक्रमः श्वः अस्ति तदर्थं ते आगताः, परन्तु कथं भवति एतत् अकस्मात् न भवति, किञ्चित् भवतः तत्र निर्देशः भवति, भवन्तः तत्र प्राप्नुवन्ति। तस्मिन्नेव समये ते सम्प्राप्ताः कोटाप्रदेशात्, राजस्थानस्य कोटाप्रदेशात् एते आचार्याः पुनः उपाध्यायमहोदयाः तत्र राजन्ते आचार्याः लालाशङ्कर दयालाल महोदयाः एते महान्तः लेखकाः भवन्ति, तेपि महान्तः लेखकाः भवन्ति। किञ्चित् उत्थाय तद्विषयं इदानीं ते पुनः प्रस्थिताः सन्ति आचार्य गोपालचन्द्र पाणि महोदयः, तेपि अत्र सम्प्राप्ताः आसन्। यदि अस्माकम् उत्सवः महताम् अतिथीनाम् उपस्थितौ भवति तर्हि सः उत्सवः अधिकः आगन्तव्यः सौभाग्यं भवतां तादृशी इच्छा यथा इच्छा छात्राणां भवति तथैव कार्यक्रमः भवति। आदौ ते केवलं छात्राः तत्र सम्मिलिताः स्युः। अस्माकमपि इच्छा आसीत्, महोदयानामपि इच्छा आसीत्, छात्राणामपि इच्छा आसीत्, सर्वे छात्राः तत्र सम्मिलिताः भविष्यन्ति। यदि मध्याह्नभोजनं भवति, यत् किमपि भवति तत्र सर्वेषां छात्राणां कृते तत् भविष्यति। तथैव इदानीं जायमानमस्ति, समयः स्वल्पः, कार्यक्रमः विलम्बायितः, अतः अधिकं न वक्तव्यं। मम कृते तु अवसराः भवन्त्येव भवद्भिः सह वार्तां कर्तुम् अग्रे करिष्यामः। इदानीं पश्यन्तु, अहं यदा प्रमाणपत्राणि हस्ताक्षरं कृतवान् तदैव ज्ञातवान् कियत्यः प्रतियोगिताः अत्र अनुष्ठिताः। पश्यन्तु, द्रवीणां संख्यां यदि पश्यति तर्हि ज्ञातुं शक्नुवन्ति कियत्यः प्रतियोगिताः सञ्जाताः। मम कृते अवसरः नासीत् यत् सर्वासु प्रतियोगितासु साक्षात् उपस्थाय तस्य आनन्दं ग्रहीतुं, किन्तु मध्ये कुत्रचित् अहं गतवान्। यः सांस्कृतिकः कार्यक्रमः, सुन्दरः कार्यक्रमः आसीत्। यते रमाकान्तसाह महोदयः तत्र रेकर्डिङ्ग् कुर्वन्तः आसन्, मया लैव् कर्तुं न शक्यते। एतादृशः सुन्दरः कार्यक्रमः भवति, लैव् भवेत् त्वरया लैव् कृत्वा तथापि रेकर्डिङ्ग्
पुरस्कारग्रहणाय मध्याह्नभोजनमपि प्रतीक्ष्यते। अतः बहु किमपि नोक्त्वा ये अस्माकम् अनुरोधम् अङ्गीकृत्य शैक्षिक अधिष्ठातारः छात्रः सुदूरात् दिल्लीप्रदेशात् तत्र आगत्य कार्यक्रमे अस्माकम् उत्साहं वर्धयन्ति। तेषां कृते धन्यवादं निवेद्य ये संयोजकाः छात्रावासस्य अध्यक्षाः महता उत्साहेन महता उल्लासेन छात्रैः सह मिलित्वा एषः कार्यक्रमः आयोजितः। छात्राणाम् उत्साहं दृष्ट्वा अहं प्रमुदितोऽस्मि। अतः अवसरेऽस्मिन् सर्वेभ्यः सर्वाभ्यश्च शुभकामनाः प्रदाय अन्ते च आदौ च अन्ते च सर्वोपरि च मान्यानां कुलपति महोदयानाम् आचार्य श्रीनिवास वर्गेणी महोदयानाम् आरमण्यं प्रार्थन्यं च स्वीकृत्य विरमामि विस्तरामि। धन्यवादः। आचार्येभ्यः भूयो भूयो धन्यवादः। वर्तमान प्रथमे जेहेतु लेडीज फार्स्ट तेणु गाँव लेमन राइस प्रतियोगिता द्वितीय स्थान अधिकार करछन्ती लक्ष्मीप्रिया बेहेरा। जोरदार करदार गई मंच पर स्वागत करबा। सार मान को अनुरोध करछि जे हम प्रतिभागी मानकु पुरस्कार वितरण लेमन रेस महोदयः आचार्य पूर्णचन्द्र उपाध्याय महोदयः मञ्चोपरि आगच्छन्तु। छात्राणाम् उत्साहवर्धनार्थम् अन्ये च वरिष्ठाः आचार्याः ये वर्तन्ते तराई महोदयः अनुपमा कृष्ण महोदयः शम्भुनाथ मालिक महोदयः गणपति शुक्ल महोदयः भवन्तः प्रशस्ति द्वितीय वर्ष लक्ष्मीप्रिया बेहेरा लेमन रेस प्रतियोगिता द्वितीय स्थान अधिकार करछन्ती। इदानीं समागतेभ्यः अतिथिभ्यः सम्मानं करिष्यन्ति अस्माकं विदेशवर्याः एवं च छात्राः। अतः करतालध्वनि पुरस्सरं तेषां स्वागतं कुर्मः। लक्ष्मीप्रिया बेहेरा द्वितीय स्थान अधिकार करछन्ती लेमन रेस रे। अनिता महंत शास्त्री खाड़ियर अनिता महंत जोरदार करदार के स्वागत करिबा। एवं लेमन रेस रे प्रथम स्थान अधिकार करछन्ती प्रकृति प्रियदर्शनी गुरु शास्त्री सेकेंड ईयर प्रकृति प्रियदर्शनी गुरु।
प्रहलाद साहू प्रहलाद साहू जगदीश ठाकरे देवरत मिश्र Girls music chair तृतीय स्थान अधिकार करछन्ती इतिश्री बेहरा राजश्री सेकेंड इयर इतिश्री बेहरा द्वितीय स्थान अधिकार करछन्ती विश्वकर्पिता साहू शास्त्री थर्ड इयर विश्वकर्पिता साहू प्रथम स्थान अधिकार करछन्ती स्वाति प्रदा राउत शास्त्री थर्ड इयर स्वाति प्रदा राउत म्यूजिक चेयर प्रथम पुरस्कार তারপরে বয়েস পেইন্টিং তৃতীয় স্থান অধিকার করছেন আদিত্য কুমার বক্সি শাস্ত্রী খায়র তৃতীয় স্থান অধিকার করছেন সরোজ কুমার মিশ্র প্রথম স্থান অধিকার করছেন বিশ্বজিৎ রাম সিং প্রথম স্থান অধিকার করছেন তারপরে লাল শটপুট তৃতীয় স্থান অধিকার করেছেন শুভশ্রী সোরেন শাস্ত্রী খায়র তৃতীয় স্থান অধিকার করেছেন রানী সাহু শাস্ত্রী সেকেন্ড ইয়ার রানী সাহু প্রথম স্থান অধিকার করেছেন শাশ্বতী প্রিয়দর্শনী আচার্য লাল শটপুট स्वस्ति प्रियदर्शनी आचार्य अंशुमान आचार्य प्रथम स्थान अधिकार करछन्ती आशुतोष बेहरा प्रथम स्थान प्रकृति प्रियदर्शनी शास्त्री सेकेंड ईयर प्रकृति प्रियदर्शनी गुरु एवं विनर दीप्तिमयी पन्ना विनर चेस कॉम्पिटिशन boys quiz competition third prize Sudhanshu Shekhar Das द्वितीय पुरस्कार सत्यनारायण शतपथी प्रथम पुरस्कार स्वयंभू प्रसाद करो
କମିଟିରେ ଯେଉଁ ଯେଉଁ ପିଲାମାନେ ଅଛନ୍ତି ଦୟାକରି ବୁଥ୍ କମିଟିରେ ଯେଉଁ ଯେଉଁ ପିଲାମାନେ ଅଛନ୍ତି ଲାଇବ୍ରେରୀ ପାଖକୁ ଯାଆନ୍ତୁ। ଆଉ ଯେଉଁ ଯେଉଁ ପୁରସ୍କାର ବାକି ରହିଲା ତାହା ଲଞ୍ଚ ପରେ ଦିଆଯିବ। ସାର୍ମାନଙ୍କୁ ମୁଁ ଧନ୍ୟବାଦ ଅର୍ପଣ କରୁଛି। ଆଉ ସମସ୍ତେ ଅପେକ୍ଷା କରି ରୁହନ୍ତୁ। 3ଟା ବେଳେ ସାଂସ୍କୃତିକ କାର୍ଯ୍ୟକ୍ରମ ସହିତ ବାକି ପୁରସ୍କାର ବିତରଣ କରାଯିବ। ଧନ୍ୟବାଦ।